भ्यो नमः। हरिः ओम्। श्रीनारायणीयम्। कृष्णाय वासुदेवाय देवकीनन्दनाय च नन्दगोपकुमाराय गोविन्दाय नमो नमः। सान्द्रानन्दावबोधात्मकम् अनुपमितं कालदेशावधिव्याम् निर्मुक्तं नित्यमुक्तं निगमशतसहस्रेण निर्भास्यमानम् अस्पष्टं दृष्टमात्रे पुनरुरुपुरुषार्थात्मकं ब्रह्मतत्त्वं तत्तावद्वादि साक्षात् गुरुपवनपुरे हन्तभाग्यं जनानाम्। एवं दुर्लभ्यवस्तुन्यपि सुलभतया हस्तलब्धे यदन्यत् तन्वा वाचादिया वा भजति बत जनः क्षुद्रतैव स्फुटेयम्। एते तावद्वयं तु स्थिरतरमनसा विश्वपीडापहत्यै निःशेषात्मानमेनं गुरुपवनपुराधीशमेवाश्रयामः। सत्वं यत्तत्पराभ्याम् अपरिकलनतो निर्मलं तेन तावद् भूतैर्भूतेन्द्रियैस्तेव पुरिति बहुशः श्रूयते व्यासवाक्यम्। तत्स्वच्छत्वाद् यदच्छादित परसुखचिद्गर्भनिर्भासरूपम् तस्मिन् धन्यारवन्ते श्रुतिमतिमधुरे सुग्रहे विग्रहे ते निष्कम्पे नित्यपूर्णे निरवधि परमानन्दपीयूषरूपे निर्लीनामेकमुक्तावली सुगतमे निर्मला ब्रह्मसिन्धौ कल्लोलोलासतुल्यं खलु विमलतरं स्वमाहुस्तदात्मा कस्मान्नो निष्कलस्त्वं सकल इति वचः त्वत्कला स्वेव भूमन् निर्व्यापारोऽपि निष्कारणमजभजसे यत्क्रियामीक्षणाख्यां तेनैवोदेति लीला प्रकृतिरसति कल्पाविकल्पादिकाले तस्याः संशुद्धमंशं कमपि तमतिरोधायकं सत्त्वरूपं सत्त्वं धृत्वा ददासि स्वमहिमा विभवा कुण्ठवैकुण्ठरूपम् तत्ते प्रत्यग्रदाराललितकला यावलीकेलिकारं लावण्यस्यैकसारं सुकृतिजनदृशां पूर्णपुण्यावतारम् लक्ष्मीनिःशङ्कलीला निलयनम् अमृतस्यन्दसन्दोहमन्तः सिञ्चत् सञ्चिन्तकानां वपुरुनुकलये मारुताकारणाः कष्टाये सृष्टिशेषा बहुतरवखेला महाजीवभाजाम् इत्येवं पूर्वमालोचितमजित मया नैवमद्याभिजाने नो चेत् जीवाः कथं वा मधुरतरमिदं त्वद्वपुश्चित्रसार्द्रम् नेत्रे श्रोत्रे च पीत्वा परमरससुधाम्भोधिपूरेर्मेरन् नम्राणां सन्निधत्ते सततमपि पुरस्तैरनव्यक्तितानपि अत्तान् कामानजस्रं वितरति परमानन्दसान्द्रागतिं च इत्थं निःशेषलभ्यो निरवधिकपरः पारिजातो हरे त्वं क्षुद्रं तं शक्रवाटी ध्रुवमविलसति व्यर्थमर्तिरजोऽयं कारुण्यात् काममन्यं ददति खलु परे स्वात्मतस्त्वं विशेषात् ऐश्वर्याधीशतेऽन्ये जगत्परजने स्वात्मनोऽपीश्वरस्त्वं त्वय्युच्छेरारमन्ति प्रतिपदमधुरे चेतना स्फीतवाग्याः पञ्चात्मा रामनेवेत्यतुल गुणगणाधारशौरे नमस्ते
विश्वतेजोहराणां तेजस्संहारि वीर्यं विमलमपि यशो निःस्पृहैशोभगीतम् अङ्गासङ्गा सदा श्री अखिलविदसि न क्वापि ते शङ्गवार्ता तद्वातागारवासिन्नुरहर भगवच्छब्दमुख्याश्रयोऽसि सर्वत्र गोविन्द नाम संकीर्तनं गोविन्द गोविन्द श्रीकृष्ण शरणं मम